ராம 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 ராம் ராம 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 ராம் ராம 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 ராம் ராம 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 ராம். ஸ்ரீமத் வால்மீகி ராமாயணம் சுந்தரகாண்ட பாராயணம் 57th Sargam. Here the Hanuman is, after starting from the place of Sri Lanka, he is now reaching the north shore of that place, and in this Sanskrit slogam all are requested to pray for yourself and your family and the entire universe. Sabda panchashah sargah उत्तरधीर प्राप्ति शशंद्र कुमुदम रम्यम शार्गकारंडवम शुभम दिश्य श्रवण कादंबमभ्र शैलालसाध्वरम पुनर्वसु महामीनम लोहितांग महाग्रहम ऐरावत महाद्वीपम स्वाति हंस विलोलितम वादसंगाद जालोर्वि चंद्रांशु शिशिरांबुमद भुजंग यक्ष गंधर्व प्रबुद्ध कमलोद्भलम हनुमान मारुतगदेर महानौरिव सागरम अपारम परिश्रांतम विप्लुवेषु गणार्णवम कृशमान इवाकाशम धारादिवमिलोन्निगन्ने हरन् निवस नक्षत्रम गगनम शार्गमंडलम मारुदश्यात्मज श्रीवान् कविर्व्योमोचरो महान् हनुमान् मेघजलानि विकर्षन्निव कच्छति पाण्डरारुणवर्णानि नीलमाञ्जिष्ठगानि च हरिदारुणवर्णानि महाप्राणि सगासिरे प्रविचन्न प्रजालानि निष्पदं च पुनः पुनः प्रत्यन च प्रकाशं च चन्द्रमा इव लक्ष्यते सदं देशमनुप्राप्तः सुहृद्दर्शनलालसः ननाद हरिशार्दूल लाङ्कूलं साप्यगम्यवत् विविता प्रगणापन्न कोचरोदवलाम्भरः दृश्य धनुर्वीरस्तदा चन्द्रायते अम्बरे दार्याचमानो गगने भपासे वायुनन्दनः धारयन्मेघबृन्दानि निष्पदं च पुनः पुनः न तन्नादेन महता मेघश्वनमहाश्वनः प्रवरान् राक्षसान् हत्वा रामविश्राव्यशात्मनः आकुलां नगरीं कृत्वा व्यदयित्वा च रावणम् अर्धयित्वा बलं घोरं वैदेहीमभिलाद्य च आजकाममहातेजाः पुनर्मध्येन सागरम् पर्वतेन्द्रं सुनापं च समुपश्रुप्य वीर्यवान् जामुक्ता इव नारचो महावेगो अप्युभागदः स किञ्चिदनुसम्प्राप्तः समालोक्य महागिरिं महेन्द्रं मेघशङ्काशं ननाद हरिपुङ्गवः सपूरयामास कविर्दिशो दशशमन्तदः न तन्तनातेन महता मेघश्वनमहाश्वनः सतं देशमनुप्राप्तः सुहृद्दर्शनलालसः ननाद हरिशार्दूला लाङ्कूलं साप्यगम्बयत् दर्शनादत्यमानस्य सुपर्णचरिते पतिः
फलतीलाश्य घोषेण गगनं शार्कमण्डलम् येदुदत्रोन्धरे धीरे समुद्रस्य महाबलाः पूर्वं संविष्टिताः शूराः वायुपुत्रादि दृक्षवः महतो वायुदुन्नस्य दोयदोष्येव गर्जितं गश्रुवश्रुते तथा घोषमुरुवेगं हनुमतः दे दीनवदना सर्वे शुश्रुवुः घाननौकशः वानरेन्द्रस्य निर्कोशं वर्जन्य निनतो भमम् निचं च ननतो नातं वानरास्ते समन्थनः पपूवुरुत्सुखा सर्वे सुहृद्दर्शनकाङ्क्षिणः जाम्बवान् सहस्रेष्ठ प्रीति संहृष्टमानसः उपामन्द्रे हरिन् सर्वाणीनां वसनम् अब्रवीत् सर्वदा कृता कार्यो असौ हनुमान् नात्र संशयः न ह्याकृतकार्यस्य नाद एवं विदो भवेत् दश्यबाहुरुवेकं च निनादं च महात्मनः निचं यहरयो हृष्टो हमुद्भेदुस्तदुस्तुतः देनघाग्रात्नगाक्राणि शिखराश्खराणि च बृहष्टा समपद्यन्त हनुमन्तं तितृषवः दे प्रीताः भादबक्रेषु गृह्य शाखासु पुष्पिताः वासांसीव प्रकाका च समाविद्युन्तवानरः गिरिगह्वरसंलीनो यथा गर्जति मारुदः एवं जजर्ज बलवान् हनुमान् मारुदात्मजः दप्रमप्र गणशङ्कासमाभदन्तं महाकविं दृष्ट्वा देवानराः सर्वे दस्तुः प्राञ्चलयस्तताः तदस्तु वेकवान्यस्य किरेर्गिरिनिव कविः निपपाद महेन्द्रस्य शिखरे पादबागुले हर्षेणो पूर्यमानो असौ रम्ये भर्वद निर्जरे छिन्नभक्ष इलाकाशात् पपाद धरणीधरः तदस्ते प्रीतमानसः सर्वे वानरपुङ्गवाः हनुमन्तं महात्मानं परिवार्योपदस्थिरे परिवार्यच्छते सर्वे परां प्रीतिमुपापदा बृहष्टवदना सर्वे दमरोगमुपागतम् उपायानानि शाताय मूलानि च बलानि च प्रत्यर्चयन् हरिश्रेष्ठं हरयो मारुदात्मजं हनुमांस्तु गुरुन् वृद्धाञ्जे जाम्बवतु प्रमुगांस्तताः कुमारमङ्गदं सैव सोऽवन्ददमहाकविः सत्ताप्यां भूजिदः पूज्य कविपिच्छ प्रसादिदः तृष्टासीदेदि विभ्रान्त संक्षेपण न्यवेदयेत् निशसादच्च हस्तेन गृहीत्वा वालिनसुतं रमणीये वनोद्देशे महेन्द्रस्य क्रेस्तदा हनुमानब्रवीत् दृष्टस्तदा दान् वानरर्षभान् अशोकवनिगा संस्था तृष्टा च जनकात्मजाः रक्ष्यमाणा सुकोराभि राक्षसी प्रणिन्दिता एकवेणीधरा बाला रामदर्शनलालसा उपवासा परिश्रान्ता जडिला मलिनागृशा ततो दृष्टेति वसनं महार्दमम् अप्रुदो भवम् निचं यमारुदे सर्वे
मुदिताः वानरा अभवन् क्ष्वेलन्यन्ये नतन्यन्ये गर्जन्यन्ये महाबलाग चक्रुक्किलिगिलामन्ये प्रतिगर्जन्ति शावरे केषु दुष्टितलाङ्कूलाः प्रहृष्टा गविगुञ्जराः अञ्जिता यदतीर्णानि लाङ्कूलानि प्रव्यव्यत् अपरे च हनुमन्तं वानरा वानरोभवम् आप्लुभ्य गिरिशृङ्खेभ्यः संसृशन्ति स्म हर्षिताः उग्धवाग्यं हनुमन्त मङ्गद हनुमन्तमङ्गद स्तमाला ब्रवीत् सर्वेषां हरिवीराणां मध्ये वाचमनुद्दमम् सद्वे वीर्येन ते कच्चित् समो वानर विद्यते यदवब्लुद्य विस्तीर्णं सागरं पुनरागदग जीवितस्य प्रादादा नस्त्वमेको वानरोदम त्वत्प्रसादात् समे श्यामः सिद्धार्थ राघवेण तुः अहो स्वामिनी दे भद्र्यहो वीर्यमहो त्रिदिः दृष्ट्या दृष्टा द्वया देवी रामपत्नी यशस्विनी दृष्ट्या त्यक्षेति कागुस्तः शोकं सीता वियोगजं ततो अंगतं हनुमन्तं जाम्बवन्तं च वानराः परिवार्य प्रमुदिता भेजिरे विपुलाचिलाः शोधुगामा समुद्रस्य लङ्कनं वानरोत्तमः दर्शनं साभिलङ्काया सीताया रावणस्य च दस्तुः प्राञ्जलयः सर्वे हनुमद्वदनोन्मुखाः दस्तौ धद्राङ्गदः श्रीमान् वानरैर्बहुभिर्वृतः उपास्यमानो विबुधैर्दिवि देवपतिर्यता हनुमता कीर्तिमता यशस्विना तदाङ्गते नाङ्गद भक्तबाहुना मुता तथा अध्यासितमुन्मदन्महन् महीधराग्रं ज्वलितं श्रियाभवत् इति श्रीमद्रामायणे सुन्दरकाण्डे सप्तपञ्चाशः सर्गः। Thus, Srimad Valmiki Ramayanam Sundarakaanda Parayanam, sage Srimad Valmiki clearly explained in this 57th Sargam that the Hanuman, after reaching the place after jumping the place from Sri Lanka, he is reaching the north shore. Thus, all are requested to chant this mantra. Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram, Rama Rama Jaya Raja Ram, Rama Rama Jaya Sita Ram. जय बोल आंजनेय मूर्ति की जय।